ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। पदिनांगावद अध्यायं गुणत्रय विभागयोगः। परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिम् इतो गताः। इतं ज्ञानम् उपाश्रित्य मम साधर्म्यम् आगताः। सर्गेऽपि नोपजायन्ते त्रलयेन यतन्ति च। मम यो निर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं। संभवत् सर्वभूतानां ततो भवति भारत। सर्वे योनिषु कौन्तेय मूर्तयः संभवन्ति याः। तासां ब्रह्म महद्योनिः अहं बीजप्रदप्पिदा। सत्त्वं रजस्तमैति गुणा प्रकृतिसंभवाः। निबध्नन्ति महाबाहो देहे देहिनम् अव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयम्। सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानग। रजोरागात्मकं विद्धि कृष्णासङ्गसमुद्भवम्। तत्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमस्तु अज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमाद आलयस्य निद्राभिः तन्निबध्नाति भारत। सप्तं सुखे सञ्जयति रजकर्मलि भारत। ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत। रजस्तमश्चाभि भूयसत्त्वं भवति भारत। रजस्सत्त्वं तमश्चैव तमःसत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। लोभप्रवृत्तिरारम्भः कर्माणि अशमःस्पृहा। रजस् एतानि जायन्ते विवृद्धे वरदर्शभ। अप्रकाशो प्रवर्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहप्रत्। तदोत्तमविदां लोकान् अमलान् प्रतिबध्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते। तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्म न सुकृदस्याहुः सात्विकं निर्मलं फलं। रजसस्तु फलं दुःखम् अज्ञानं तमसफलम्। सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च। प्रमादमोहौ तमसो भवतो अज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः। जघन्यगुणवृत्तिस्ता अधो गच्छन्ति तामसाः। नान्यं गुणेभ्य कर्तारं यथा दृष्टानुपश्यति। गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति। गुणानेतान् अतीत्यत्री देहि देहसमुद्भवान्। जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते। अर्जुन उवाच कैर्लिङ्गैस्त्रिगुणान्नेतान् अतीतो भवति प्रभो। किमाचार कथं चैतां त्रिगुणान् अतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च नोऽहमेव च पाण्डव। न द्वेष्टि संप्रवृत्तानि न निवृत्तानि काङ्क्षति। उदासीन न वदासीनो गुणैर्यो न विचाल्यते। गुणा वर्तन्त इत्येव यो वतिष्ठति नेङ्गते। समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः। तुल्यप्रिया प्रियो धीरः
तुल्य निंदात्म संस्तुति ही मानापमानयोस्तुल्य तुल्यो मित्रारिपक्षयोः सर्वारंभ परित्यागी गुणादीत स उच्यते मांच योग्य विचारेण दक्ति योगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मनो हि प्रतिष्ठाहम् अमृतस्य अव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ओम श्री ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे शिक्षणार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः।